आह देवा यद्यज्ञम् तन्वानाः अबध्नन् पुरुषम् पशुम् कञ्यज्ञम् वरीषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्ता साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वौतः सम्भृतम् पृषदाज्यम् पशुगुस्ता गुश्चक्रे वायुव्यान आरण्यानग्राम्याश्चये तस्माद्यज्ञात् सर्वौतः

का ोरो पाद उच्यते ब्राह्मणो अस्य मुखमासीत् बाहोराजन्यः कृतः ऊरो तदस्येद्वैष्यः पद्भ्या शूद्रो अजायत चन्द्रमामनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्य आसीदन्तरिक्षम् शीर्ष्णाद्यौ समवर्तत र्दिश्रोत्रात् तथा लोकाकुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् सस्तु पारे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वाभ्युवदन्यदास्ते ए धाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमेयन्त देवाः तानि धर्माणि प्रथमान्यासन्न ते हनाकर्म हिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भोतः पृथिव्ये रसा आचर्मणः समवर्तताति तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे ए एदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवम् विद्वानमृत नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयन्त तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताति तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाचानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानुमृतय भवति नान्यः पन्था विद्यते यनाय

शन्नो अस्त्वद्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 विष्णोर्नुकम् वीर्याणि प्रवोचञ्यः पार्थिवानिमिरजागुस्तु सदस्तम् विचक्रमाणस्त्रेधोरुगायः तदस्य प्रियमपिपातो अस्याम् नरो यत्र दे पर्यवो मदन्ते उरुक्रमस्य स हि बन्धुरित्था विष्णो पदे परमे मद्भ उत्सः प्रतदद्विष्णस्तव ते वीर्यायः कुचरोगिरिष्टाः यस्यो ऋष त्रिषु विक्रमणेष्व दीक्षीयन्ति भुवनानि विश्वाः परो मात्रया वित्से विचक्रमे पृथिवेतान् क्षेत्राय विष्णुर्मणचेतशस्यन् द्रुमासो अस्त्या कीरा योजना सहार कुर्तिं सुज्ञिमा चकारा कर देवा प्रसिद्वे मेष एतां विचक्रमे चतरचत्रमाहित्वा प्रविष्टनो रस्तो तवा सस्तवियां त्वेशक गोक्यस्य सस्तविरस्तिरामा ओम जातवेद सेशनवा मसोमा यतो अतो निदहातिवेदहां चन्नपरशदति द्रुगानिविश्वा नावे वसिंदुन दोरितां केतुने ता मग्नेवर नां तपसाज्जो लंते मवयरो चनिं कर्माकले सुजुष्टाम दुर्गाम देवे गुशरणमहम प्रवत देव सुतारसीतारसी नमः अग्रे तुम्बार यानुयो अस्मान स्वस्तिव्रते दुर्गानि विश्वाः कोष्ठब्रस्त्वे वहुलान उर्वे भवातो कायतन यायशयोऽह विश्वानिनो दुर्गाहां जातवेदस्तिं दुर्नाभादुरितात्� अग्ने अत्र अस्माकं बोध्य कविता तनोनाह रतनायते गो समानु उग्रम अग्नि गोवेम परमात् दुर्गाणि विश्वाख्यम देवो अतिदुरितात्य गृहे रत्नोशिकमेद्यो द्वरेषु सनाथो तानम स्वाञ्चाग्नेतनुवम् विप्रयस्वास्मभ्यञ्जसौ भगवायस्व गोभिर्जुष्टमयुजो निषित्तम् तवे इन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसारो वैष्णवीम् लोक इहमादयन्त श्रद्धयाग्निः समिध्यते श्रद्धया विन्दते हविः श्रद्धाम्भगस्य मूर्धनि वचसा वेदयामसि प्रियगुः श्रद्धे ददतः प्रियगुः श्रद्धे दुदासतः प्रियम् भोजेषु यज्वसो इदगम् उदितम् कृधे यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवम् भोजेषु यज्वसो अस्माकमुदितम् कृधे श्रद्धान् देवायुजमानाः वायुगोपा उपासते श्रद्धाकुम्रदय्ययाको ओत्या श्रद्धया हूयते हविः श्रद्धाम् रातर्हवामहे श्रद्धाम् मध्यम् दिनम् परे सूर्यस्य निमृचे श्रद्धे श्रद्धा पयेहमा श्रद्धा देवानधिवस्ते श्रद्धा विश्वमिदम् जगत श्रद्धाम् कामस्य मातरम् हविषा वर्धयामसि ब्रह्म यज्ञानम् प्रथमम् पुरस्तात् विषीमतः सुरचो वेन वि आवह स बुद्ध्या उपमा अस्य मिष्टाः सतश्च योनिमसतश्च विवह पिता विराजाम् अन्तरिक्षम् विश्वरूपाविवेश कमर्कैरभ्यर्चन्ति वत्सम् ब्रह्म सन्तम् ब्रह्मणा वर्धयन्तः ब्रह्मदेवान जनयत ब्रह्म विश्वमिदम् जगत ब्रह्मणः क्षत्रम् निर्मितम् ब्रह्म ब्राह्मण आत्मना अन्तरस्मिन्निमे लोकाः अनन्तर्विश्वमिदम् जगत् ब्रह्मैव इव भूतानाम् ज्येष्ठम् येन हतिस्पर्धितुम् ब्रह्मन् देवास्त्रयस्त्रिपुंशत ब्रह्मन्निन्द्र प्रजापते ब्रह्मन् हविश्वा भूतानि नावेवान्तः समाहिता चतस्राशाः प्रचरन् त्वग्नयः इमन्न यज्ञ नयतु गतम् पिन्वन्न ब्रह्म समिद्धवत्याहुतीनाम् हरिणीम् सुवर्णचतस्रजाम् चन्द्राम् हिरणयी लक्ष्मीम् जातवेदो महावह ताम् महावह जातवेदो लक्ष्मीमनपगामिनी यस्यागुहिरण्यम् विन्देयम् गामश्वम् पुरुषानहम् अश्वपोरागुरतमद्यागुहप्रबोधिनीम् श्रियम् देवेमुपह्वये श्रीर्मा देव्यर्जुषताम् कागुसोऽस्मिताम् हिरण्य प्राकारामार्द्राञ्ज्वलन्तीम् कृताम् तर्पयन्तीम्पह्वये श्रियम् निश् चन्द्राम् प्रभासामिषसा ज्वलन्ति कुशलीम् लोके देवजुष्टामुदाराम् ताम् रणमहम् प्रवध्ये अलक्ष्मीर्मेण्यताम् ताम् आदित्यवर्णे तपसोदि जातो वनस्पतिस्तव वृक्षोत तिल्वः तस्य पलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतमाङ्गेव सकः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृतिम् ददातु मे कृत्विपासाम् अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सभा निर्णतमे ग्रहात् गन्धद्वारा दुरादर्श्याम् नित्यपुष्टाम् करीषिणि ईश्वरे गु सर्वभूतानाम् तामिहोपाह्वये श्लिम् मनसः काममा कोतिम् वाच सत्यमशी महि शोनागुरुपमन्नस्य मयि श्लेश्यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रिय वासे मे कुले मातरं पद्मलिनी आपस्त्र सिद्धांच क्रे तब समे गृ देवी मतर गुश्रिय वासे मे कु आर्द्रुष्कणी पुष्टि बिंगला आं पद्मलिनी चंद्रा हृणमयी लक्ष्मी जातवेदो मद्रकी मृष्टि सुवर्णा हेम मलिनी सूर्याी लक्ष्मी जातवेदो मह ताम् आवहजात वेदो लक्ष्मीमनपगामिनी यस्याभिहिण्यम् प्रभूतम् गावो दास्योष्वा अन्विन्देयम् पुरुषानहम्म यस्य चिह्प्रयतो भूत्वा जिहुयादाज्यमन्महम्म सूक्तम् पञ्चतशक्तम् च श्रीकामस्य तदम् पद्मानने पद्म ऊरु पद्माक्षि पद्मसम्भवे तन्मे भजसि पद्माक्षेन सौ ओ्यम् अश्विलायी धनायी महाधनम मे लवता सर्वका मे पुत्र पौत्र धनम धस्तिश्वाजातिथ प्रजानाम् भवसि माता आयुष्मन्तम् करोतु माम् धनमग्न्यर्धनम् वायुर्धनम् सूर्योधनम् वाय। वसुः धनमिन्द्रो बृहस्पतिर्वरुणम् धनमस्तु ते वैनते यसोमम् वृत्रः सोमम् धनस्य सोमिनोक्यम् ददातु सोमिनः न क्रोधो न च मात्सर्यम् न लोभो न भवन्ति कृतपुण्यानाम् भक्तानाम् शिशु उक्तम् जपेत् सरस्विजनिलये सरोजास्ते धवलतराम् शुकगन्धमा आल्य शोभे भगवति वर्लभे मनोज्ञे त्रिभुवनभूतिचरि प्रसीद मह्यम् विष्णुपत्नीम् क्षमाम् देवीम् माधवेम् माधव प्रियाम् लक्ष्मीम् प्रियसकीम् देवीम् नमाम्यच्युत वल्लभाम् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्ना लक्ष्मीः धी प्रचोदयात् श्रीरवर्चस्वमायुष्यमारो अग्यमाविधाच्चोपमानम् महीयते धनम् धान्यम् पशुम् बहुपुत्र लाभम् शतसंवत्सरम् दीर्घमायुः या सा पद्मासनस्ता विपुलकटितटे पद्मपत्रा यता क्षीगम्भीरा वर्तनापि स्तनभरिणमिता शुम्भ्रवस्तोत्तरयीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगण खचितै स्नापिता हेमकुम्भैर्नित्यम् सा मम पद्महस्तृहे सर्वाङ्गलीता सिद्धलक्ष्मीर्मोक्ष लक्ष्मीर्जय लक्ष्मीर सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश प्रसन्ना वरदास्त मे वरांकोपाशमी मुद्राई महंतीं कमला समस्ताकोटिद्युतिमात्र भजे हाद्रा जगदीश लक्ष्मीम् क्षीरसमुद्रराजतमयाम् श्रीरङ्गनामेश्वरीम् दासे पोत समस्त देवोनिताम् लोकैकदीपाङ्कुराम श्रीमन्मन्द कटाक्षलब्ध विभवद् ब्रह्मेन्द्र गङ्गाधराम् तान्त्रैलोक्य कुटुम्बिनीम् सरसृजाम् वन्दे मुकुण्डप्रियाम् सर्वमङ्गल माङ्गल्ये शिवे सर्वार्थसाधिके शरण्येत्रम् गौरी नारायणि नमोऽस्तु ते ॐ मेधा देवे जुषमाना न आगा अद्विश्वाची भद्रा सुमनस्य माना त्वया जुष्टानुदमाना दुरुक्ता आन्ध्रद्वदेम विदधे सुवीराः त्वया जुष्टऋषिर्भवति रेवे त्वया ब्रह्मा गतश्रीरत त्वया जुष्टश्चित्रम् विन्दते वसुसानो नो जुषस्वद्रविनो न मेधे मेधाम् इन्द्रो ददातु मेधाम् देवि सरस्वती मेधाम् मे अश्विनावुभावा धत्ताम् पुष्करस्रजा अप्सरासु चया मेधा गन्धर्वेषु चयन्मनः देवे इम् मेधा सरस्वती आमाम् मेधासुरभिर्जुषता गुस्वाहा मेधा आम मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या ऊर्जस्व पयसा पिन्वमाना सामा आधा सु प्रतीकाजुषंता मयि मेधां मयि प्रजा मयि अग्निस्तेजोदधातु मयि मेधां मयि प्रजा मयि इन्द्र इन्द्रियम् ददातु मयि मेधां मयि प्रजा मयि सूर्यो ब्राजोदधातु समावतु स नौ सानाव भुरत्व सा वीर्यङ्करवावहै तेजस्विनावधितमस्तु माभिद्विषावहै ये ॐ शान्तिः ब्रह्मजज्ञानम् प्रथमम् पुरस्तात् विसि मतः सुरचो वेन आवह्रिया उपमा अस्य विष्टाः स्वतश्च योनिमसतश्च विमः पिता विराजामृषभोरयीणाम् अन्तरिक्षम् विश्वरूप आविवेश तमर्कैरभ्यर्चन्ति वत्सम् ब्रह्म सन्तम् ब्रह्मणा वर्धयन्तः ब्रह्मदेवान जनयत ब्रह्म विश्वमिदम् जगत ब्रह्मणः क्षत्रम् निर्मितम् ब्रह्म ब्राह्मण आत्मना अनन्तरस्मिन् लोकाः अनन्तर्विश्वमिदम् जगत ब्रह्मैव भूतानाम् ज्येष्ठम् तेन कोरहति स्पर्धितुम् ब्रह्मम् देवास्त्रयस्त्रिपुंशत ब्रह्मन्निन्द्र प्रजापति ब्रह्मन्नविश्वाभूतानि नावीवान्तः समाहिता चतस्र आशाः प्रचरन्त्वग्नयः इमन्नो यज्ञन्नन्नयतप्रजानन्न कृतम् नवीरम् ब्रह्म समिद्धवत्याहुतीनाम् आगावो अग्मन्वतभद्रमक्रन्न सीदन्तु गोष्ठेरणयन्त्वस्मे प्रजापतेः पुररूपा इह स्युः इन्द्राय पूर्वे ऋषसो दुहानाः इन्द्राय ज्वने प्रणते च शिक्षति उपे भुयो भुयो ददाति नः स्वम् मुषायते भूयो भूयो रीमदस्य वर्धयन् नेखिल्ले निददातिले वयम् नता न शन्ति न भातितस्करः नयिना अमित्रापि दर्श्यते देवाद्युश्चयाभिर्यजते ददाति च योगित्ताभिः स च जैगोपतिः सह नता का ता अर्वा रेणुकाकाटो अश्नुते न शग्नस्कर्तत्रमुपयन्ति ता अभि रुगायमभयन्तस्य ता गावो मर्त्यस्य विचरन्तेऽज्वनः गावो भगो गाव इन्द्रो मेच्छात् गावः सोमस्य प्रथमस्य भक्षः इमायागावस्य जना स इन्द्रः इच्छा मे द्रुता मनसा चिदिन्द्रम् योऽयङ्गावोमेत यथा कृषञ्चित् आश्लेलञ्चित् कृणथा सुप्रतीकम् भद्रम् गृहम् कृणद भद्रवाचः बृहद्वावय उच्यते सभासो प्रजापते सूयवस गुरिशन्तेः शुद्धा अपः सुप्रपाणे पिबन्तेः मामस्तेन ईशतमाकशपुंसः परिवो हेति रुद्रस्य वृञ्जात् उपेतमुपवर्चनम् आसु गोषोपकृच्छताम् उपर्षभस्य रेतसे अपि इंद्रतम विद्ये तासु उरया चंद्रमसा विश्ववृत्तमा महते तेजोम समुद्रजतो दिवे सामा आत्मनाचरतस सामचारिना यो अवृतम न मे जाह उत पर अर्म्या दिवो न रश्मीग्रस्त न्यवे उपुवंते भुवना कविक्रत सूर्याचंद्राचर तो हताते पते युम् विश्व युद्धा उव सूरिया चंद्रमसा विचक्षण विश्वरावरी वो भाव्या म् मतिमन्ता मयिव्रता विश्वोपरि प्रतरणातरन्त सुवर्विदा ऋषये भूरिरश्मे सूर्याहि चन्द्रामसुत्वे शदर्शत मनस्विनो भानुचरदोऽनुसन्धिवम् अस्य श्रवो नद्यः सप्त वा पृथिवे दर्शतम् अस्मै सोऽया चन्द्रमसाभिचक्षे एकमिन्द्रचरतो विचर्तुरम् पूराच परम् चरतो विमायेतो शिशो क्रीडन्तौ पर्यातो अध्वरम् विश्वा अन्यष्टे रुदो रन्या विदध्जायते पुनः जयः पावका यासु जातः कश्यपो यास्विन्द्रः अग्न्यागर्भन्तरे विरूपास्तानापश्च भवन्तो यासा गुराजा वर्णो इत्यादि मध्ये सत्यं हृदयोपश्यञ्नानां मदश्च तस्यो या पावकस्तान आपश्य गुस्यो ना भवन्तो यासा अन्देवा दिवि त्रणमन्ति अंतरिक्षे बहुदा भवन्ते यास प्रतिवेम पयसोन्दन्ति शुक्रास्थाना आपश्य गुस्यो ना भवन्तो शिवे नमा चक्षुषा पश्यता पश्यवे आतनोपस्पृत्तत्वं मे सर्वागो अग्नेयुरप शशदो हुवे वोमयमर्तो बलमो जानित